अष्टलक्ष्मी ध्यानश्लोकः। श्री आदिलक्ष्म्यै नमः। द्विभुजाञ्च त्रिनेत्राञ्च साभयां वरदान्वितां पुष्पमालाधरां देवीं अम्बुजासनसंस्थितां पुष्पतोरणसंयुक्तां प्रभामण्डलमण्डितां सर्वलक्षणसंयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवीं मकुटीचारबन्धनां सौन्दर्यनिलयां शक्तिम् आदिलक्ष्मीमहं भजे। श्रीसन्तानलक्ष्मी नमः। जटामकुटसंयुक्तां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानिसङ्काशां करुणापूरिताननां महाराज्ञीं च सन्तान लक्ष्मीं इष्टार्थसिद्धये। श्रीगजलक्ष्मी नमः। चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयिनां वराभयकरोज्ज्वलाम् ऊर्ध्वं करद्वये चाब्जं दधतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे। श्रीधनलक्ष्मी नमः। किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकुञ्चकस्तनीं ध्यायेत् धनलक्ष्मीं मनोहराम्। श्रीधान्यलक्ष्मी नमः। वरदाभयसंयुक्तां किरीटमकटोज्ज्वलाम् अम्बुजं चेक्षुशालिं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमत्तां मनोहारी रूपां धान्यश्रियं भजे। श्रीविजयलक्ष्मी नमः। अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशीं च किरीटमकटोज्ज्वलां श्यामाङ्गी कोमलाकारां सर्वाभरणभूषितां
खड्गं पाशं ददाचक्रम् अभयं सव्यहस्तके खेटकं चाङ्कुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभासौन्दर्यशोभितां हंसारूढां स्मरे देवी विजयप्रदे श्रीधैर्यलक्ष्म्यै नमः। अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तप्तकाञ्चनसङ्काशां किरीटमकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्नवीततरां शुभाम् अभयं वरदं चैव भुजयोः सव्यवामयोः चक्रं शूलं च बाणं च शङ्खं चापं कपालकं दधतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे। श्री ऐश्वर्यलक्ष्म्यै नमः। चतुर्भुजां द्विनेत्रां च वराभयकरान्विताम् अब्जद्वयकरां भोजाम् अम्भुजासनसंस्थितां सुवर्णघटोराभ्यां प्लाव्यमानां महाश्रियं सर्वाभरणशोभाढ्यां शुभ्रवस्त्रोत्तरीयकां चामरग्रहणारीभिः सेवितां पार्श्वयोर्द्वयोः आपादलम्ब्यवसनां करण्डमकुटां भजे। इति अष्टलक्ष्मी ध्यानश्लोकं सम्पूर्णम्।